अस्मत्परमगुरुभ्यो नमः ओम अस्मत्परमेष्टि गुरुभ्यो नमः ओम अस्मत्सर्वगुरुभ्यो नमः प्रणम्य शिरसा देवं नारायणमशेषगं रमावक्षोजकस्तूरी पंकमुद्रितवक्षसं श्रियपतिमहं वंदे श्रीवैकुंठनिकेतनं पंचरात्र प्रवक्तारं आद्यं नारायणं गुरुं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नंति सततं विश्वक्सेनं तमाश्रये అందరూ మీ యొక్క గోత్రములో నామధేయము నక్షత్రము మీ కుటుంబంలో సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పం చేయండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పించండి, మిగిలిన వారు అమ్మవారిని ప్రార్థన చేయండి. ఎల్లారూ ఉంగలోడియ గోత్రం నామధేయం నక్షత్రం కుటుంబతల ఎల్లారోడియ నామధేయ నక్షత్రం మనసుల ఒక వాటి సంకల్పం పండుంగో. संकल्पम पन्न तिरिंजवा संकल्पम पन्नुंगो तेरियादवा तायारियुं परुमालियुं प्रार्थना पन्निकोंगो. सर्वेशां भक्तजनानां क्षेमस्थैर्य विजय वीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवांचता फलसिद्ध्यर्थं आरोग्य दृढगात्र वज्रशरीराभिवृद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थं कल्याण महोत्सवं आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. Thank you.
यपोदासपुनादुमा पुनन्तु मादेव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद् पवित्रेण पुनाहिमा शुक्रेण देवदीत्यत् अग्ने कृत्वा कृतो गुम्रणो यत्ते पवित्रमर्चसि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्यै भक्वीस्तनवो वीतपृष्ठाः तया मदन्तस्य धमाद्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मापुनातो वातप्राणेने शिरोमयोभोः या वा पृथिवी पयसापयोभिः सुतावरी यज्ञे मापुनीतां रहद्भिस्तवितस्रिभिः परिषिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यपावमानी रध्येति ऋभिस्संवर्धकं रसं सर्वगं सबोधमश्नाति सुदितं मातरिश्वना पावमानीर्यो रध्येति ऋभिस्संवर्धकं रसं तस्मै सरस्वतीदुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्त्ययनेः सुदुर्घाहि पयस्वतीः ऋभिस्संवर्धोरसः ब्राह्मणे समृद्धकं हितं पावमानेऽर्थिसन्तुनः यमल्लोकमथो अमं कामान् समर्थयन्तुनः देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुर्घाहि घृतश्च्युतः ऋषिभिः संभृतोरसः ब्राह्मणे समृद्धकं हितं येन देवा पवित्रेण आत्मानं पुनः तेन सहस्रधारेण पावमान्यपुनन्तु प्राजापत्यं पवित्रं सुतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुणीमहे इन्द्रस्तु नीति सहमापुनातो स्वामस्वस्त्यापरुणसमीचमो राजा ब्रह्मणाभिपुनातु मा जातवेदामोर्जयन्त्यापुनातो भोद्भवस्वः अच्छयो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी सस्यरस्तुनः मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजं सन्नो अस्तद्विपदे सञ्जदस्पदे ॐ शान्ति शान्ति शान्तिः स्मे केवषधेर्न जनयामी ते दिवो वृष्टिमसृजंतावंतस्थोपज्यवतीषधयो जायता जाता पितरो विषेण लिंपन
आसाजक्त्वारुप्यन्तैते ते ब्रुवन् कैदमिच्छमकरिति वयं भागधेयमिच्छमाना इति पितरो ब्रुवन् किं वा भागधेयमिति अग्निहोत्र एव नाप्यस्तित्य ब्रुवन् तेभ्य एतद्भागधेयं प्रायच्छन् यद्धृत्वा निमाष्टि ततो वेदवोषधीरस्वदयन् एवं वेद सदन्ते स्मा ओषधयः एवत्समुपावासजन् इदन्नाहव्यं प्रदापयेति सोऽब्रवीद्वरमरणै समारात्रेर्जातन्नदोहन् आसङ्गवं मात्रा सहचराणीति तस्माद्वत्सञ्जातन्दसरात्रेर्न दोहन्ति आसङ्गवं मात्रा सहचरति वारे मृतज्ञस्य तस्मात्वत्सकं सकं दृष्टधयकं रुद्रोघातुकः अधि सन्धयति प्रजापतिरग्निमसृजता तं प्रजा अन्वसृज्यन्त तमभागमुपास्ता सोऽस्य प्रजाभिरपा आक्रामत् तमवरुरुत्समानोऽन्वयेत् तमवरुधन्नाशक्नोत् सदबोधप्यता सोऽग्निरुपारमदाता विवैश्य प्रजापतिरिति सरराटादुदमृष्टा तद्भृतमभवत् तस्माद्यस्य दक्षिणतः केशावृष्टाः काञ्जेष्टलक्ष्मी प्राजापत्येत्याहुः यत्र राटा दुदमृष्टा तस्माद्वराटे केशा न सन्ति तदग्नौ प्रागृह्णात् तद्व्यचिकित्सत् युहवाणी तद्विचिकित्सा ये जन्मा एवं विद्वानपि चिकित्सति मसीय एव चेतयते संवागभ्यवदज्जुहुदीति सोऽब्रवीत् कास्त्वमसीति त्वैव दैवादित्यब्रवीत् स्वजुहोत्स्वाहेति अस्वाहाकारस्य जन्म एवग्रस्वाहाकारस्य जन्म वेद करोति स्वाहाकारेण वीर्यम् यस्यैवं मृदुरस्वाहाकारेण जुह्वति भोगायैवास्य हुतं भवति तस्याहुत्यै पुरुषमसृजता द्वितीयमजुहोत् सोऽस्वमसृजता द्वितीयमजुहोत् कामसृजता चतुर्थमजुहोत् सोऽभिमसृजता पञ्चममजुहोत् स्वजामसृजता सोऽग्निरभिभेद् आहुतिभिर्वैमाप्नोतीति स प्रजापतिं पुनः प्राविशत् तं प्रजापतिरब्रवीत् जायस्वेति सोऽब्रवीत् किं भागधेयमभिजनिष्यैति तुभ्यमे वेदगंहोयाता इत्यब्रवीत् स एतद्भागधेयमभ्यजायत अग्निहोत्र तस्मादग्निहोत्रमुच्यते तद्धूयमानमादित्योऽब्रवीत् माहौषीः उभयोर्वैना वेददिति सोऽग्निरब्रवीत् कथं नो होष्यन्तीति सायमेव तुभ्यं जुहवन् प्रातर्वाक्यमित्यब्रवीत् तस्मादग्नये सायकं हूयते सूर्याय प्रातः अग्नेये वैरात्रिः ऐन्द्रमहः यदनुदिते सूर्ये प्रातर्जुहुजात् उभयमेवाग्नेयज्ञस्यात् उदिते सूर्ये प्रातर्जुहोति तथाग्नये सायकं हूयते सूर्याय प्रातः रात्रिं वानप्रजा प्रजायन्ते अह्नात् प्रतिष्ठन्ति यत्सायं जुहोति नैव तेन जायते उदिते सूर्ये प्रातज्जुहोति प्रत्येव तेन तिष्ठति प्रजापतिरगामेत प्रजा येयेति स एतदग्निहोत्रं मिथनमपश्यते तदुदिते सूर्ये जुहोत् यजुषाण्यत् तोष्णीमन्यत् तदा वै स प्राजायत यस्यैवं मृदुष उदिते सूर्येऽग्निहोत्रं जुह्वति त्वैव जायते अथो यथा दिवा प्रजानन्नेति तादृगेव तत् अथो खल्लाहुः।
गृहे वसतः यस्तयारण्यगमराधयत्यन्यन्ना भूवा वसदा पृच्छतीति अग्निं वावादित्य सायं ब्रविशति तस्मादग्निर्दोषान्नक्षन्दसे उभे चेतसि सम्पद्येते उद्यन्तं वावादित्यमग्निरणसमारोहति तस्मात् धूम एवाग्नेर्दिवादृशे यदग्नये सायं जुहुजात् मा सूर्याय वृश्चेत यत्सूर्याय प्रातर्जुहुजात् आग्नये वृश्चेत देवताभ्यः समदं दध्यात् अग्निर्ज्योतिर्ज्योतिस्सूर्यः स्वाहेत्येव सायकं हतव्यम् ज्योतिर्ज्योतिरग्निस्वाहेति प्रातः तदोभाभ्यागं सायकं हूयते उभाभ्यां प्रातः न देवताभ्यः समदं दधाति अग्निर्ज्योतिरित्याह अग्निर्वैरेतोधाः प्रजाज्योतिरित्याह जायवास्मै प्रजनयति सूर्योज्योतिरित्याह प्रजास्वैव प्रजाता सुरेतो दधाति ज्योतिरग्निस्वाहेत्याह प्रजा एव प्रजातास्यां प्रतिष्ठापयति तोष्णीमुक्तरामाहुतिञ्जुहोति क्षणत्वाय प्रजात्यै यदुदिते सूर्ये प्रातर्जुहुयात् यथातिथये प्रदृताय शून्याय वसथायाहात्यगं हरन्ति तादृगेव तत् वाह तदस्तद्भवतीत्याहो यत्सन वेदास्मै तद्धरन्तीति तस्माद्यदोषसञ्जुहोति तदेव सम्प्रति अथो यथा प्रार्थमौषसं परिवेवेष्टि रुद्रो वा एषः यदग्निः पत्नी स्थाली यन्मध्येऽग्नेरधिश्रयेत् रुद्राय पत्नीमपि दध्यात् समायुका स्यात् उदीचोऽङ्गारान्निरोह्याधिश्रयति पत्नी गोपीथाय यन्तां करोति युगा भवति धर्मो वा एषोऽशान्तः आहारः प्रवर्त्यते यदग्निहोत्रं प्रतिषिञ्चेत् पशुकामस्य शान्तमिव हि पशव्यं न प्रतिषिञ्चेत् ब्रह्मवर्चसकामस्य समिद्धमिव हि ब्रह्मवर्चसम् अथो खलु प्रतिषिच्यमेव यत्प्रतिषिञ्चति तत्पशव्यं यज्जुहोति तद्ब्रह्मवर्चसि उभयमेव कः अच्युतं वा एतदस्माल्लोकात् अगतमेव लोकं यच्छतं हविरणभिहारितम् अभिज्योतयति अभ्येवैनद्धारयति अथो देवत्रयवैनद्गमयति पर्यग्निकरोति रक्षसां प्रहत्यै त्रिपर्यग्निकरोति त्रयाविद्धेज्ञः अथो मे ध्यत्राय यत्प्राचीनमुत्प्रासयेत् सुचार्पयेत् यद्दक्षिणा स्यात् यत्प्रत्यक् पत्नीकं सुचार्पयेत् प्रीचीनमुद्वासयति एतावैनां भ्रान्तादिक् कामेवेनोत्पादयति शान्तैः पत्मकरोति यज्ञाप्य सन्दत्ति तिष्ठपति उभैव तत्कृणाति चतुर्णयति चतुष्पादपशवः पशूने वावरुन्धे सर्वान् पूर्णानुन्नयति सर्वे हि पुण्याराधाः अनोज उन्नयति प्रजाया अनोजे नत्वाय अनोच्चेवास्य प्रजार्धुका भवति संरचति व्यावृत्यै आहोस्यन्नुपसादयेत् यदहोस्यन्नुपसादयेत् यदान्यस्मापनिधाय अन्यस्मै प्रयच्छति तादृगेव तत् आस्मै निश्चेत तदेव गार्हवत्येऽधिश्रयति तेन गार्हवत्यं व्रीणाति निरविभेद् आहुतयो माच्ये सन्तीति एतागं समिधमवश्यत् दो वा अग्नावाहुदयो ध्रियन्त तेन गं समयच्छत् तत्समिधः समित्वं समिधमादधाति समेवैनयच्छति आहुदीनां धृत्यै अथो अग्निहोत्रमेवेद्ध्वमत्करोति आहुदीनां प्रतिष्ठेत्यै
ब्रह्मवादिनो वदन्ति यदेकाकं समिधमाधायत्वे आहुति जुहोति अथ कस्यागं समिधि द्वितीयामाहुतिं जुहोतीति यद्वे समिधादध्यात् धातृव्यवस्मै जनयेत् एकाकं समिधमाधाय यजुषाण्यामाहुतिं जुहोति उभे एव समिद्वति आहुति जुहोति तास्मै भ्रातृव्यं जनयति आदीप्तायाञ्जुहोति समिद्धमिवहि ब्रह्मवत्सम् अथो यथाति छिञ्ज्योतिष्कृत्वा परिवेवेष्टि तादृगेव तत् चतुरुन्नयति विजुहोति तस्मात् द्विपाच्चतुष्पादमद्धि अथो द्विपद्येव चतुष्पदः प्रतिष्ठापयति तरावतीं मयि देवा आहुतिमजुहवः वातिमसुराः भवन् परासुराः यं कामये तपसीयान् स्यादिति कनीयस्तस्य पूर्वकं हत्वा उत्तरं भूयो जुहुयात् एषा वा उत्तरावत्याहुतिः तान् देवा अजुहवः तदस्ते भवन् यस्यैवं जुह्वति भवत्येव यं कामये तपापीयान् स्यादिति भूयस्तस्य पूर्वकं हत्वा उत्तरं कनीयो जुहुयात् एषा वा अवाच्याहुतिः तामसुरा अजुहवः तदस्ते परा भवन् यस्यैवं जुह्वति परैव भवति त्वोपसादयत्यजामित्वायाम् अथो व्यावृत्ते गार्हवत्यं प्रतीक्षते अननोऽध्यायिनमेवैनं करोति अग्निहोत्रस्य वै सानुरस्ति अय्यर्च्छेत् यज्ञस्थानुमृच्छेत् एष वाग्निहोत्रस्य स्थानुः यत्पूर्वाहुतिः तायदुत्तरयाभिजुहुयात् यज्ञस्थानुमृच्छेत् अधिहाय पूर्वामाहुतिं जुहोति यज्ञस्थानमेव परिवृणक्ति अथो भ्रातृव्यमेव त्वातिक्रामति अवाचीनकं सायमुपमार्ष्टि एत एव तद्दधाति ऊर्ध्वं प्रातः प्रजनयत्येव तत् ब्रह्मवादिनो वदन्ति चतुरुन्नयति विजुहोति अथक्वत्वे आहुति भवत इति अग्नवैस्ता नरैति ब्रूयात् एष वा अग्निर्वैस्ता नरः यद्ब्राह्मणः उक्त्वा द्विप्राश्नाति अग्नावेव वै स्वानरे द्वे आहुति जुहोति यद्जुहोति द्विर्निमाष्टे द्विप्राश्नाति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति ब्रह्मवादिनो वदन्ति ्यमग्निहोत्रमिति वैश्वदेवमिति ब्रूयात् यद्यजुषा ज्योति वयेन्द्राग्नं यत्तूष्णीं तत्प्राजापत्यं यन्निमास्ति तदौषधीनां यद्वितीयं तत्पितॄणां यत्प्राश्नाति तद्गर्भाणां तस्माद्गर्भा अनश्नन्तो वर्धन्ते यदा चामति तन्मनुष्याणां लङ्गर्यावृक्षा चामति आत्मनो गोपीधाय
निष्टपतिस्वकागत्यै उद्दिशति सप्तर्षिरेव प्रीणाति दक्षिणापर्यावर्तते स्वमेव वीर्यमनुपर्यावर्तते तस्मात् दक्षिणोऽर्ध आत्मनो वीर्यावत्तरः अथो आदित्य सीमावर्तनुपर्यावर्तते भूत्वा प्रसमिन्धे ब्रह्मवाचसस्य समिध्यै न बर्हिरनुप्रहरेत् असग्रस्थितो वा एष यज्ञः यदग्निहोत्रम् यदनुप्रहरेत् यज्ञम् विच्छिन्द्यात् तस्मान्नानुप्रहृत्यम् यज्ञस्य सन्तत्यै अपोनिनयति अवभृथस्यैव रूपमगः ब्रह्मवादिना वदन्ति अग्निहोत्रप्रायणा यज्ञाः किम्प्रायणमग्निहोत्रमिति वत्सो वा अग्निहोत्रस्य प्रायणम् अग्निहोत्रं यज्ञानाः तस्य पृथिवी सदः अन्तरिक्षमाग्नेन्द्रं यौरहविद्धानम् दिव्या आपप्रोक्षणयः ओषधयो बर्हिः वनस्पतय युद्मः दिशः परिधयः आदित्योपः यमानः पशुः समुद्रो वभृथः संवत्सरस्वगागाः तस्मादाहिदाग्नेः सर्वमेव बर्हिष्यं दत्तं भवति यत्सायं जुहोति रात्रिमेव तेन दक्षिण्यां कुरुते प्रातः आहरेव तेन दक्षिण्यं कुरुते यत्ततो ददाति सा दक्षिणा यावन्तो वै देवा अहुतमादन् सर्वस्यैव समवदाय जुहवः तस्मादाहुः अग्निहोत्रं वै देवागृहाणां निष्कृतिमवश्यन्निति यसायं जुहोति रात्रिया एव तद्धृताज्याय यजमानस्यापराभावाय यत्प्रातः अह्न एव तद्धृताज्याय यजमानस्यापराभावाय यत्ततोऽश्नाति उतमेव तद् वयोपयसा जुह्यात् पशुकामस्य एतद्वा अग्निहोत्रं मिथुन य एवं वेद प्रजया पशुभिर्मिथुनैर्जायते इमामेव पूर्वया दुहे अमोमुत्तरया अधिश्रित्योत्तरमानयति यो नामेव तद्रेतसिञ्जति प्रजनने आज्येन जुहुयात् तेजस्कामस्य तेजो वा आज्यम् तेजस्येव भवति पयसा पशुकामस्य एतद्वै पशूनागं रूपं रूपेणैवास्मै पशूनवरुन्धे पशुमानेव भवति दध्नेन्द्रियकामस्य इन्द्रियं वै दधि इन्द्रियाप्येव भवति वाग्वाग्रामकामस्य औषधा वै मनुष्याः भागधेयेनैवास्मै सुजाता नवरुन्धे ग्राम्येव भवति अयज्ञो वा एषः यो सा चतुरन्नयति चतुरक्षरकारसन्तरम् अधन्तरस्यैषवर्णः उपरि वहरति अन्तरिक्षं वामदेव्यस्यैषवर्णः विद्युहोति व्याक्षरं बृहद् बृहद एषवर्णः अग्निहोत्रमेव तत्सामन्वत्करोति यो वा अग्निहोत्रस्योपसदो वेद उपैनमुपसदो नमन्ति उन्नीयोपसादयति पृथिवीमेव प्रीणाति होष्यन्नुपसादयति अन्तरिक्षमेव प्रीणाति भूत्वोपसादयति शिवमेव प्रीणाति एषा वा अग्निहोत्रस्योपसदः एवं वेद उपैनमुपसदानमन्ति दत उपसत्तारम् यो वा अग्निहोत्रस्याश्रावितं वृत्त्याश्रावितकं होतारं ब्रह्माणमषड्कारं वेद तस्यत्वेवहुतं प्राणो वा अग्निहोत्रस्याश्रावितम् अपानप्रत्याश्रावितं मनोहोता चक्षुर्ब्रह्मा इमेषोऽषड्कारः य एवं वेद तस्यत्वेव हुतं सायञ्यावानश्च वै देवा प्रातर्यावानश्चाग्निहोत्रिणो गृहमागच्छन्ति
तान यन्न तर्पयेत् प्रजयास्य वसुभिर्वितिष्ठेरन्न यत्तर्पयेत् तृप्तायेनं प्रजया वसुभिस्तर्पयेयुः सजोर्देवैः स्वायं यावभिरिति सायकं संमृशति सजोर्देवैः प्रातर्यावभिरिति प्रातः ये चैव देवाः स्वायं यावानो ये च प्रातर्यावानः भयागस्तर्पयति तेन नृप्ता प्रजया वसुभिस्तर्पयन्ति अरुणोऽस्माहौपवेशिः अग्निहोत्र एवाहकं सायं भ्रातर्वज्रं भ्रातृव्येभ्यः प्रहरामि तस्मान्मत्पापीयागुंस भ्रातृव्या इति चतुरुन्नयति विर्जुहोति समित्सप्तमी सप्तपदाशक्वरी साक्वरो वज्रः अग्निहोत्र एव तत्सायं भ्रातर्वज्रं यजमानो भ्रातृव्याय प्रहरति भवत्यात्मना परास्य भ्रातृव्यो भवति प्रजापतिरकामयदात्मन्वन्मे जायेतेति तस्यात्मन्वत जायत अग्निर्वायुरादित्यः प्रजापतिरहोषीदात्मन्वन्मे जायेतेति तस्य वयमजनिष्महि जायदान्नात्मन्वदिति तेजुहवः प्राणानामग्निः तनु वै वायुः चक्षुष आदित्यः तेषागं हुताद जायत गौरेव तस्यैवयसिव्यायच्छन्त माहुतादनिममेति ते प्रजापतिं रश्नमायन् आदित्योऽग्निमब्रवीत् तन्नौ सहासदिति कस्यैकोऽहौषीदिति प्रजापतिरब्रवीत् कस्यैक इति प्राणानामहमित्यग्निः तनुवा अहमिति वायुः चक्षुषोऽहमित्यादित्यः एव प्राणानामहौषीत् तस्य हुतादजनेति अग्नेर्हुतादजनेति तदग्निहोत्रस्याग्निहोत्रत्वं गौर्वा अग्निहोत्रं य एवं वेदगौरग्निहोत्रमिति प्राणापानाभ्यामेवाग्निगं समर्थयति अव्यर्थुकः प्राणापानाभ्याम् भवति य एवं वेद तौ वायुरब्रवीत् अनुमा भजतमिति यदेवकारः वत्येऽधिसृत्याहवनीयमभ्युत्रवान् तेन त्वां प्रीणानित्यब्रूतान् तस्माद्यत्कारः वत्येऽधिसृत्याहवनीयमभ्युत्रवति वायुमेव तेन प्रीणाति प्रजापतिर्देवता सृजमानः अग्निमेव देवतानां प्रथममसृजत सोऽन्यदा लभ्यमवित्वा प्रजापतिमभिपर्यावर्तत समृत्योरभिभेद सोममादित्यमात्मनो निरमीत तं हुत्वा पुराण् पर्यावर्तत ततो वै समृत्योमपाजयत्।
निर्वीभूत तमेवोपासरत् स एवै नन्ददौन्नयति आत्तिवाच्छतेजवानः यदग्निमुद्धरति वसवस्तर्क्यग्निः तस्मिन् यस्य तथा विदेजुक्वति वसुष्वेवाग्निहोत्रगं हतं भवति गायन्धेते रुद्रास्तर्क्यग्निः तस्मिन् यस्य तथा विदेजुक्वति रुद्रेवाग्निहोत्रगं हतं भवति लभते आदित्यास्तस्यग्निः तस्मिन् यस्य तथा विधेयुक्वते कोतमानस्वधनस्वभवान् कल्याणः
तस्मिन् यस्य तथा विदे क्वदि आदित्येष्वेवास्याग्निहोत्रकम् हुतम् भवति सर्व एव सर्वस इन्मादीप्तो भवति स्वे देवास्तस्यग्निः तस्मिन् यस्य तथा विदे क्वदि विश्वेष्वेवास्य देवेष्वग्निहोत्रकम् हुतम् भवति नितरामर्चिरुपा वै तिरोहिणीकेव भवति इन्द्रस्तग्निः तस्मिन् यस्य तथा विधेयुक्वति इन्द्र एवास्याग्निहोत्रकम् हुतम् भवति अङ्गारा भवन्ति तेभ्योऽङ्गारेभ्योर्चिरुदेति प्रजापतिस्तर्क्यग्निः तस्मिन् यस्य तथा विधेयुक्वति प्रजापतामेवास्याग्निहोत्रकम् हुतम् भवति सरोऽङ्गाराध्यो हन्ते ब्रह्मतर्क्यग्निः तस्मिन् यस्य तथा विधेयुक्वति ब्रह्मण्येवास्याग्निहोत्रकम् हुतम् भवति पशुषु रुद्रेष्वादित्येषु विश्वेषु देवेषु प्रजापतौ ब्रह्मणे अपरिवर्गमेवास्यैतासु देवतासु हुतम् भवति यस्यैवं विदुषोऽग्निहोत्रम् जुह्वति यवोचैन देवं वेदाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो यं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ಗುಟ್ಟುಗಳ ದಾನಿಗೆ ಕೋ
Thank you.